मेनुत्तमाय च कुमते च नमः ह्रस्वाय च भामनाय च नमो बृहते च वर्गेयते च नमो वृद्धाय च समृद्धे च नमो ज्ञाय च प्रथमाय च नमः धीराय च नमः शीघ्राय च शीभ्याय च नमः ऊर्म्याय मध्वान्याय च नमो नादेयाय च द्वितीयाय च नमो ज्येष्ठाय च कनिष्ठाय पूर्वयाय च परयाय च नमो मध्यमाय च पगर्वाय च नमो जगण्याय च बुद्ध्याय च नमः शोभ्याय च प्रतिधर्याय जाम्याय च सेम्याय च नमः श्लोक्याय च वसान्याय च नमः उर्वर्याय च खल्याय च नमो भण्याय च कक्षाय श्रवाय च प्रतिश्रवाय च नमः शुकेनाय च शुरधाय च नमः शूराय च भवेदिने च नमो बिल्मिने च कवचिने च नमो बर्मिने च श्रुताय च श्रुतने